सौभाग्यम स्नेहदास्मि बर्हेदनः अयम् मोहर्तस्तु मोहर्तमस्तोः श्री जीवनञ्जलिदीपारं लक्ष्मीञ्जीरसमुद्ररहजतनयहं श्रीरङ्गधामेश्वरीं दासीभूतसमस्तदेववनिदहं लोकैकदेवहं पुराहं श्रीमन्मन्दहकटहष्टलब्धैववद्ब्रह्मेन्द्र गङ्गा बालार्घकोटिप्रतिभाहं त्रिनेत्राहं वदेऽहमं वाहं जगदीश्वदन्दां मातुर्नमामि कमले कमलायताक्षी श्रीविष्णुत्तमलवासिनी महाजनेभ्यो ब्राह्मणेभ्यो नमः आजम्य प्राणारायम्याः हस्तं प्रक्षाल्याः प्रक्षाल्याः अन्तरक्षन्दलक लक्ष्मीनारायणाभ्यां महेश्वराभ्यां माणि हिरण्यभाभ्यां सजीवरुन्द्राभ्यां आजम्य प्राणारायण्याः हस्तं प्रक्षाल्याः केशवाय स्वाः ॐ नारायण स्वाहा गोविन्दाय नमः विष्णुमय नमः मधुसूदनाय नमः त्रिविक्रमाय नमः ॐ वामनाय नमः हरिहर श्री गुरुचरण सन्निधौ अस्मिन् वर्तमानेन व्यवहारिकाण्डमानेन प्रभवारि श्रीयान्तिधो वासरात् वासरस्तुज्यवासरे शनैर्मन्दवासरे स्थिरवा विशेषण विशिष्टायाम् अस्याम् सुमतिदौ अस्याः भगवति श्री वेङ्कटेश्वरस्वामि देवता परिपूर्ण कृपा कटाक्ष सिद्ध्यर्थेन अस्य जागरल मौली साई बाबू नामधेयस्या धर्मवत्नी समेतस्य सह कुटुंबानां श्रीमान् सुदामदे पवित्रे परिशुद्धे वृद्धे रग्ने समुद्धे आपो असुनी देवरस्मासु चक्षोः प्राणमेनो देहि भोगम् ज्योतिस्य सूर्यमचरन्ते मनोमदेः प्रणयाः नस्मस्ते अमृतं वै प्राणः अमृतमाप प्राणानि दास्तमक्वेदि महागणाधिपतये नमः ध्यायामि ध्यानं समर्पयामि आवाहयामि नवरत्नगजितसिंहासनं समर्पयाद्यं समर्पयामि हस्तयोः वर्ग्यं समर्पयामि मुखे आचमनीयं समर्पयामि भुजारिकस्नानं समर्पयामि आवैष्टामयोः भोस्तानभोजनदात्रः महेरणाक्षतेष्वधमश्वसांसस्त्यवादेनहंसधीरमात्रः तस्मादरङ्गमावहिष्यस्याय जन्मदहापोजनेधात्रः स्नानान्तर्मुखे शुद्धा आचमनीयं समर्पयामि सौभाग्य सुगन्ध सुब्रह्मण द्रव्याणि समर्पयामि योजितं प्रियं गृहाण मङ्गलं देवीति एकदा ब्रह्मण महर्षि एकदेव यजमान आयुस्तेजो तथा सम्राजञ्च विराजञ्चाभिश्रेर्यासनोग्रहे लक्ष्मीराष्ट्रे जातवे लोकामिष्टं प्रसन्देदुः अभिप्रदानागे श्रियामा परिपादयः सुमुखश्चैकसन्तश्च कपिलोदकन्निका नामकृतण्डशोर्पकर्णो हिरण्यकस्कन्दपूर्वजा षोडशैतान्यामः प्रयच्छुणीयागे विद्यार्मयोहे च प्रवेशनमे सर्वसहरामे सर्वकार्येषु विघ्नस्तस्य विद्महे कृतुण्डाय धीमहि तन्नो दन्ति प्रचोदयादो वक्रतुण्ड ॐ आधो निर्विघ्नेन देश्री आदिदेवतः लक्ष्मीं क्षीरसमुद्रणानित्रयां श्रीरङ्गधामेश्वरीं दासीभूतसमस्तदेववनिदहं लोकैकदीपहं पुराहं श्रीमन्मन्दहकटाक्षलब्धैवब्रह्मेन्द्र गङ्गाधरां त्वां त्रैलोक्यब्रह्मिणीं स्वरसिवहं वन्दे मुकुन्दं कमलायेन अनुग्रह प्रदानं
మంగళం గోధరేంద్రాయ మనీయ గుణాత్మనే చక్రవర్తి ధనోజాయ సార్వభౌమాయ మంగళం వేద వేదాంత వేద్యాయ మేఘశ్యామ నమోద్ధే ఉంజాన్ మోహన రూపాయ పుణ్య శ్లోకాయ మంగళం కళ్యాణార్థుత గాత్రాయ కామితార్థ ప్రదాయనే శాసనరే లోకాచార్య ప్రోమే సర్వేశ్వ పౌర్వే రాజారే సత్కృతాయ మంగళం ఓం నారాయణాయ విద్మహే వాసుదేవాయ ధీమహి మహాదేవ్యై చ విద్మహే విష్ణుపత్నే చ ధీమహి తన్నో నో లక్ష్మీ ప్రచోదయాత్ మాయ యజ్ఞో కామేశ్వరో వీరేశ్వరో వీరాయ వైశ్వరాయ నారాయణాయ నమః ఓం స్వస్తి శ్రీ సాంగరాజం భవ్య భవేదాం విద్యే సర్వం విద్యే సర్వం ఓకేనా?